अद्वैतवास्तवमते प्रणमज्जनानां सम्पादनाय धृतमानवसिंहरूपम् अद्वैतवास्तवमते प्रणमज्जनानां सम्पादनाय धृतमानवसिंहरूपम् प्रह्लादपोषणरतं प्रणतैकवश्यं देवं मुदाकमपि नौमि कृपासमुद्रम् प्रह्लादपोषणरतं प्रणतैकवश्यं देवं मुदाकमपि नौमि कृपासमुद्रम् नतजनवचनरुदत्व प्रकाशकालस्य दैर्घ्यमसहिष्णु आविर्बभूव तरसाय यस्तं भानौमितं महाविष्णुम् रक्षोविदारणं यश्चक्रे हार्दं तमोहन्तुं शत्रोरपि करुणां भिन्नरहरिवपुषं नमामि तं विष्णुम् रिपुहृदयस्थितराजसगुणमेवाश्रितमिषेण करजाग्रै धत्ते यस्तं वन्दे प्रह्लादपूर्वभाग्यनिचयमहम् रिपुहृदयस्थितराजसगुणमेवाश्रितमिषेण करजाग्रै धत्ते यस्तं वन्दे प्रह्लादपूर्वभाग्यनिचयमहम् प्रह्लादं प्रणमज्जनपङ्क्तिः कुर्वन्ति दिविशदो ह्यन्ये प्रह्लादं चित्रं कुरुते नमामि यस्तमहम् रिपुहृदयस्थितराजसगुणमेवाश्रितमिषेण करजाग्रै धत्ते यस्तं वन्दे प्रह्लादपूर्वभाग्यनिचयमहम् शरदिन्दुकुन्दधगयं करजप्रविदारितासुराधीशं चरणाम्बुजरतवाक्यं तरसैवरुतं प्रकुर्वदहमीडे मुखेन रौद्रो वपुषा च सौम्य सङ्कञ्चनार्थं प्रकटीकरोषि भयस्य कर्ता भयहृत्वमेवेत्याख्य प्रसिद्धिर्यद संशयाः इति शृङ्गेरि जगद्गुरु श्री सच्चिदानन्द शिवाभिनवनुसिंह भारती स्वामिभिः विरचितं श्री